Manakam Shivatmanakam Sri Rudra Rupam Dhyayet Shuddhaspatika Sankasham Trinetram Panchavakrakam Gangadharam Dashabhujam Sarvabharana Bhushitam Neelagrivam Shashankankam Nagayajnopaketinam Vyakhradarmottariyanjavarenyamabhayapradam Kamandalvakshasotranadharinam Shulapaninam Jvalantam Pingalajatashikhamudyotatharinam Vrishaskandha samarodham umadehattadharinam Amritenatmadam shantam divyabhogasamanvidam Digdevata samayuktam surasuranamaskritam Nityam jashashvatam shuddham dhruvamaksharamavyayam Sarvavyapinamishanam rudram vevishwarupinam Evan jhatva dvijasam yakkato yajanamarabhet Achato rudrasnanachana vishekavidim yakshasyamah Aditayeva jirche smatva mutetya shushihi Vajakto brahmachari shukravasa deva vimakhasthitva Atmani devata sthapayet Prajanane brahma tishthatu Padayo vishnas tishthatu Hastayo haras tishthatu Vakvo yindras tishthatu Jathare agnis tishthatu Hridaye shivas tishthatu Kanthe vasavas tishthantu Vakre saraswati tishthatu Asikayo vayas tishthatu Najanayo sandhadityo tishthetha Vannayo rashmino tishthetha Dharate rudras tishthantu Murdhanityas tishthantu Shirasi mahadevas tishthatu Shikayam vamadevas tishthatu Krishthe pinaki tishthatu Uratashuli tishthatu Pashvajo shivashankato tishthetha Sarvato vayus tishthatu Tato vahis sarvato gnirjvala mala parivritas tishthatu Sarve shvangeshu sarva devata isasthanam tishthantu Magum rakshantu Om Agnirme vajishritaha Vakritaye kritayam vahi Aham amrite amritam brahmani Vayurme praneshritaha Prano hritaye kritayam vahi Aham amrite amritam brahmani Suryo me chakshushishritaha Chakshur hritaye kritayam vahi Aham amrite amritam brahmani Chandrama me manasishritaha Mano hritaye hritayam vahi Aham amrite amritam brahmani Disho me shrotre shritaha Shrotrakum hritaye hritayam vahi Aham amrite amritam brahmani Aho me retasishritaha Reto hritaye hritayam vahi Aham amrite amritam brahmani Prithivi me sharire shritaha Shariratum hritaye hritayam vahi Aham amrite amritam brahmani Oshati vanaspatayo me lomasu shritaha Lomani hritaye hritayam vahi Aham amrite amritam brahmani Indro me vane shritaha Vartakum hritaye hritayam vahi Aham amrite amritam brahmani Padjunyo me murdhi shritaha Murdha hritaye hritayam vahi Aham amrite amritam brahmani Ishano me manyo shritaha Manyar hritaye hritayam vahi Aham amrite amritam brahmani Atmana atmani shritaha Atma hritaye hritayam vahi Aham amrite amritam brahmani
पुनर्महात्मा पुनरायुरागात् पुनर्थानः पुनरागोतमागात् वैश्वानरो रश्मिधर्मा वृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनष्टुच्छन्दः सङ्गर्षणमोर्जस्वरूपो योऽसावादित्यः परमपुरुषस्य ये रुद्रो देवता नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दृशभो नमासात्मने गर्जनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरोढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वग्रद्वात्मने करदलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दृशभो नमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरोढपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषट् सर्वकृत्वात्मने अस्त्राय पटे भोर्भवस्वरोभिषिग्बन्धः ध्यानम् आपादालहस्तलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिस्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमेशमनिशम्रुद्रानपाकाण्डबन्धायेदीक्षितसिद्धयेदुर्वलम् विप्रो विविन्देच्छिवम् पीठं यस्य सरित्रेजनशरकलशं लिङ्गमाकाशमूर्तिं नक्षत्रं पुष्पमाल्यं गहननकुसुमं चन्द्रमण्यग्रनेत्रं कुक्षिः सप्तसमुद्रं हिमगिरिशयनं सप्तपादालपादं वेदं वक्त्रं षडङ्गं दशदिशिवसनं दिव्यलिङ्गं नमामि ब्रह्माण्डौ रात्रदेहापतितहिमरुजा भासमाना भुजङ्गैः कण्ठे काला कमन्ना कलितशशिकला चण्डकोदण्डहस्ताः त्रिलक्षारुद्राक्षमाला प्रकटितविभवा शाम्भवा मोदिदेवा रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम् गुम्भवामहे कलिङ्गवीनामुपमश्रमस्तवम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पद आनश्रृण्वन्नो निभिस्येदसादनम् ॐ महागणपतये नमः ॐ संसमे मयश्च मे प्रियञ्च मेन कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे वयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे रामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषाच मे सुदितञ्च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय नमस्ते रुद्रमण्यवहुतो दलिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादयुषः शिवतमा शिवम् बभूवते धनुः शिवाचव्यायादपदया नो रुद्रमृडया यादे रुद्र शिवादनोरघोरापापकाशिनि तया नस्तनुवासन्दमया गिरिसन्दाभिजाकशीः यामिषङ्गरिषन्दमस्ते विभर्षस्तवे
शिवांगरेत्रतांगुरुवाहिपुंसेपुरुषन्नगते शिवेनमजसात्पाकिदिशाच्छावदामसि यथानस्सर्वमिज्जगदयक्ष्मगुंसुमहासे अध्यवोजदधिवक्ता प्रथमोऽधीरोऽभिषगे अहेजश्च सर्वाल्लम्भयन् सर्वाश्रयानुधान्यः असौर्यस्ताम्रोऽरुणबुदवभ्रस्वमङ्गलः ये चेमागं रुद्राभितो यक्षुश्रुता सहस्रशोभैशाम्भेन यीमहे असंयोपसत्पतिनीलग्रीवो विलोहितः उदेनं गोपादृशन्नदृशन्नदहार्या उदेनं विश्वाभूतान्यसदृष्टो मृणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय पीडुके अथो ये अस्य सत्त्वानोहन्येभ्यो करं नमः भ्रमणं जगन्मनस्तोभयोराज्ञयोज्या धनुस्त्वगुं सहस्राक्षसदेशुधे विशेद्यशल्यानामुखा शिवो नः सुमना भव विद्यन्धनकपद्यनो विशल्यो बाणवागुम्भुत अनेशन्नः शेषव आभुरस्य निषङ्गतिः यादेः धर्मे धृष्टमहस्ते बभूवते धनुः प्रया स्वान्विश्वतस्त्वमयक्ष्मया परिभ्रुय नमस्ते अस्त्वायुधायाना ददाय धृष्टवे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्मने परिते धन्वनो हेजनस्मान्प्रणक्तु विश्वतः अथो यदि शुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिदेवेभ्यः पशूनां पतये नमो नमः सस्मिञ्जनाय त्रिषीमते पशीनां पतये नमो नमो वृहाय विव्याधिनेन्नानां पतये नमो नमो हरिलेशायोपवीतिने मुष्टानां पतये नमो नमो भवस्य हेत्ये जगदां पतये नमो नमो रुद्रा क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वायुजाय कक्षाणां पतये नमो नमो भुवन्तये वायुवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्येनां पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनां पतये नमः नमः सहमानाय दिव्याधिनः व्याधिनीनां पतये नमो नमः कृपाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिनैषुतिमये तस्करानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेदते परिचरायारण्यानां पतये नमो नमः श्रिकाविद्धो लिकागुंसद्धो मुष्णतां पतये नमो नमो जिनद्धो नक्तञ्जरभ्रक्तक्रन्दानां पतये नमो नमः उष्णेशिने गिरिचराय कुटुञ्जानां पतये नमो नमः यशमद्धो धन्वाविभ्यस्तवो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्धो सृजद्भ्यस्तवो नमो नमोऽस्यद्धो विद्युद्भ्यस्तवो नमो नमः आसीनेभ्यक्षयानेभ्यस्तवो नमो नमः स्वभद्धो जाग्रद्भ्यस्तवो नमो नमस्त्युच्छद्धो धावद्भ्यस्तवो नमो नमः सभाभ्यः सभापरिभ्यस्तवो नमो नमो अश्वेभ्योऽश्वपतिभ्यस्तवो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यस्तवो नमो नमः कुटनाभ्यस्तृकुम्भकेभ्यस्तवो नमो नमो वृक्षेभ्यो वृत्सपतिभ्यस्तवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो
इधानसमसत्यपदे चतुष्पदे विश्वम् पुष्पम् चापे अस्मिन्ननादुरम् ऋणानोरुद्रोतमयस्पृथिव्ययद्वीराय नमः विधेमते यच्छन्दयोस्तमनुरायजे पिता तदस्यापदवरुद्रग्रहीतौ मानो मानन्दमुदमानो हर्भगम् मानवुच्छन्दमुदमानवुक्षितम् मानवधे पितरम् मोदमातरम् प्रियामानस्तनवरुद्रीरः मानस्तोकेतनये मानमायुषि मानो गोषु मानो अश्वेरुरीरः वीरान्मानो रुद्रभाविदोपधे अभिस्मन्दो नमसा विधेमते आराध्ये गोर्धमुदपूरुषघ्ने क्षयद्वीराय सुन्नमस्नेते अस्तु रक्षाजनो अधिजदेव प्रोह्यधाजनः शर्म यच्छद्विवर्हा सुहिश्रुतम् गर्तसदैवानम् मृगन्न भीममुपहर्णमुग्रम् ऋणाय मित्रे दुग्रस्तवानो मन्यन्ते अस्मन्निपमन्तु सेना परिणो रुद्रस्य हेतर्वृणक्तु परिद्वेषस्य दुर्मधिरथायो अवस्थिरामघवद्धनुश्रमेभ्यस्तोपायतनयाय मृगय मीभृष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधम् निधाय कृत्यम् वदानाचर पिनाकम् विप्रदाति दीर्घविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुन्धेतयोन्यमस्मन्निवपन्तुताः सहस्रादिसहस्रधा बाहुवोस्तवहेतयः तासामीशानो भगवत्पराजीनामुखाकृति सहस्रानि सहस्रशो ये रुद्रादिहोम्याः देवागुन्सहस्रयोजने वदन्वानि तन्मसि अस्मिन्महद्यर्नवेन्द्रदिक्षे भवाधि नीलग्रीवाश्रीकण्ठाः सर्वादः क्षमाजलाः नीलग्रीवाश्रीकण्ठाजमगम् रुद्रा उपस्रिताः ये वृक्षेषु तस्मिञ्जनः नीलग्रीवाविलोहिताः ये भूतानामधिपतयो दृशिकासप्रपत्तिनः ये अन्येषु विविध्यन्निपात्रेषु विपतो जनान् ये पथाम् प्रतिरक्षयायुधायुः ये वेथानि प्रचलन् निषकाबन्धो निषङ्गिनः येतावन्दश्च भूयागुंसस्य निषोदकाविधस्थिरे तेषागुंसहस्रयोगने धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यान्येन्दरिक्षे ये धिविदेशामन्नम् पादो वर्षविषमस्ते द्वादश प्राणे दश दक्षिणा दश प्रदीयेतयो येतसोऽध्वास्तेभ्यो नमस्ते नामृणयम् दुदेयम् विष्णो यश्च नोत्रेऽस्तिलम् वोढम् भेददामि प्रियम् वगैयदामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वानुकमिवबन्धनान् मृत्योर्मुक्षीयमावृतान् यो रुद्रो अग्नो यो अप्सु यवोषतेश यो रुद्रो विश्वा भुवनार्वेश तस्मै रुद्राय नमोऽस्तु नमोऽस्तु हियस्विषस्वधन्वायो विश्वस्य क्षयति भेषजस्य इक्ष्वामहेतो मनसाय रुद्रन्नमोऽभिर्देवमसुरन्द्रस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेदयोयगुम् शिवाभिमदिषदः एते सहस्रमयुतम् पाशामृत्यो मत्याय हन्तवे पाधिज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृतवे स्वाहा ॐ नमो भगवते रुद्राय विश्वमे मृत्युमे पाहि प्राणानाम् ग्रन्थिरसि रुद्रो मामि शान्तकः तेनान्येनाप्यायस्व ॐ शान्ति शान्ति शान्तिः ुम्नेवाजभिरागतम्
वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रजतिश्च मे धेतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे पानश्च मे ध्यानश्च मे सुश्च मे चित्तञ्च महाधीनञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे वदञ्च महोदश्च मे सहस्रम आयुश्च मे जरा च महात्मा च मे धनुश्च मे जन्म च मे वल्म च मे इन्द्राणि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे देशञ्च महाधिपत्यञ्च मे मन्यश्च मे भामश्च मे वश्च मे भश्च मे देवा च मे महिमाय मे भजिमाय मे प्रतिमाय मे भस्माय मे नाधुयाय मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धाय मे जगच्च मे धनञ्च मे वशश्च मे द्विषश्च मे क्रीडाय मे मोदश्च मे जालञ्च मे जनिष्यमानञ्च मे सूत्रञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यश्च मे सुखञ्च मे सुवसञ्च मरुद्धञ्च मरुद्धिश्च मे कृत्तञ्च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे मगश्च मे प्रविदञ्च मे यन्ताक मे भर्ताय मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संवित्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे नयश्च मरुतञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषाच मे सुजनञ्च मे ऊर्च मे सुहृदाय मे वयश्च मे रसश्च मे कृतञ्च मे मधुज मे सख्यश्च मे सतेजश्च मे कृषिश्च मे वृष्टिश्च मे ऐत्रञ्च मौद्धृत्यञ्च मे रजिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे शिरिश्च मे भूयवाश्च मे नञ्च मे पुष्ट मे विनयश्च मे यमाश्च मे माषाश्च मे धिनाश्च मे रुद्राश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मे नमश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्माश्च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषञ्च मे चतुश्च मे श्यामञ्च मे रोहञ्च मे अग्निश्च महापश्च मे विरुधश्च ममोषधयश्च मे कृष्णपच्छञ्च मे कृष्णपच्छञ्च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे विद्युश्च मे भूतञ्च मे भूतिश्च मे वसुज मे वसतिश्च मे कल्मज मे शक्तिश्च मे अर्थश्च मयेमश्च महितिश्च मे गतिश्च मे अग्निश्च महिन्द्रश्च मे सोमश्च महिन्द्रश्च मे सविता च महिन्द्रश्च मे सरस्वती च महिन्द्रश्च मे पूषा च महिन्द्रश्च मे बृहस्पतिश्च महिन्द्रश्च मे मित्रश्च महिन्द्रश्च मे वरुणश्च महिन्द्रश्च मे त्वष्टा च महिन्द्रश्च मे धाता च महिन्द्रश्च मे विष्णुश्च महिन्द्रश्च मे श्विनो च महिन्द्रश्च मे मरुदश्च महिन्द्रश्च मे विश्वे च मे देवायन्द्रश्च मे पृथिवी च महिन्द्रश्च मे अन्तरिक्षञ्च महिन्द्रश्च मे द्यौश्च महिन्द्रश्च मे दिशश्च महिन्द्रश्च मे मूर्धा च महिन्द्रश्च मे प्रजापतिश्च महिन्द्रश्च मे
Shanti.